नमो नमः। मम नाम मानसी राणा। अहं केन्द्रीय संस्कृत विश्वविद्यालय श्री महाराजा रणवीर सिंह परिसरस्य शिक्षाशास्त्री द्वितीयवर्षे छात्रा अध्यापिका अस्मि। अद्य मम विषयः अस्ति पाठ्यचर्याः निर्माणस्य प्रक्रिया। करिकुलम कंस्ट्रक्शन प्रोसेस पठन पाठनं चैव क्रीडा संस्कार शिक्षणं यत्र सर्वं पाठ्यचर्या सा उच्यते। पाठ्यचर्या निर्माण प्रक्रिया शिक्षाक्षेत्रे अत्यंत महत्वपूर्णा अस्ति। अस्य प्रक्रियाः माध्यमेन शिक्षायाः उद्देश्याः विषयवस्तु शिक्षणं विधयः तथा मूल्याङ्कनपद्धतयः निर्धार्यन्ते। पाठ्यचर्या निर्माण प्रक्रिया बहुचरणात्मकः भवति। तस्य मुख्यचरणाः सन्ति। प्रथमं निर्धारणं एम्स एंड ऑब्जेक्टिव। प्रथमं शिक्षायाः उद्देश्याः स्पष्टतया निर्धार्यन्ते। एते उद्देश्याः छात्राणां सर्वाङ्गीणविकासे बौद्धिक शारीरिक नैतिक सामाजिक साधयितुं भवति। द्वितीयतः विषयवस्तुनः चयनं सिलेक्शन ऑफ कंटेंट। उद्देश्यानुसारम् उपयुक्त विषयवस्तु चयनं क्रियते। विषयवस्तु छात्राणां स्तरानुसारम् इत्यानुसारं च भवेत्। तृतीयतः विषयवस्तुनः संगठनम् ऑर्गनाइजेशन ऑफ कंटेंट। चयनात् विषयवस्तु क्रमबद्धरूपेण विन्यस्यते सरलात् कठिनं प्रति ज्ञातात् अज्ञातं प्रति च। चतुर्थः भवति शिक्षणविधीनां चयनं सिलेक्शन ऑफ टीचिंग मेथड। अधिगमं सुलभं कर्तुं विविधाः शिक्षणविधयः उपयुज्यन्ते यथा व्याख्यानपद्धति चर्चापद्धति प्रायोगिकपद्धति इत्यादयः। पञ्चमः मूल्याङ्कनम् इवाल्यूशन। अन्ते छात्राणाम् अधिगमस्य मूल्याङ्कनं क्रियते। पाठ्यचर्याः सिद्धान्तः भवति प्रथमतः बालकेन्द्रितसिद्धान्तः। पाठ्यक्रमः छात्रकेन्द्रितः भवति यत् छात्राणाम् आवश्यकताः रुचयः क्षमताः च ध्यानं क्रियते। तृतीयतः जीवन उपयोगिता सिद्धान्तः। शिक्षा जीवनस्य उपयोगाय भवेत् अतः पाठ्यवस्तु व्यावहारिक उपयोगी च भवेत्। चतुर्थः समन्वय सिद्धान्तः। विभिन्नविषयाणां मध्ये समन्वयः भवेत् येन ज्ञानं एकीकृतं भवति। पञ्चमः निरन्तरता सिद्धान्तः। शिक्षणं क्रमशः अग्रे गच्छेत् शिक्षायाः अग्रे गच्छेत्। पाठ्यचर्या निर्माण प्रक्रिया एकः सुव्यवस्थित वैज्ञानिक च क्रमः अस्ति। अस्य प्रक्रियाः उचितरूपेण पालनं कृत्वा शिक्षायाः गुणवत्ता उन्नतिः शक्यते तथा छात्राणां सर्वाङ्गीणविकासः सुनिश्चितः भवति। धन्यवादः। नमः।